साक्षात् वरसिद्धि विघ्नेश्वर परब्रह्मणे नमो नमः मधुरास्नपयामि गन्धम् साम्राणि वेसि मधुरं सुगन्धिं पुष्टिवर्धनम् गुरुवारुकमिव वन्दनान् मृत्योर्मुक्षीय मारुतात् विनायकस्वामिने नमः गन्धोदकसहिता भस्मोदकस्नानं समर्पयामि विनायकस्वामिने नमः आजने देवराजने दुर्गारोहन्त पुष्पिणीः हृदाश्च पुण्डरीकानि समुद्रस्य गृहाणि आजने देवराजने दुर्गारोहन्त पुष्पिणीः हृदाश्च पुण्डरीकानि समुद्रस्य गृहाणि विनायकस्वामिने नमः मधुना स्रवयामि यो वां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अवां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति स एवं वेद यो वामायतनं वेद आयतनवान् सांग सपरिवार श्री विनायक परब्रह्मणे नमो नमः गंట ఉంటుంది తీసుకోండి గంట వనస్పత్య ధ్వనయర్దే ఇక్కడ ఉంటుంది विनायकस्वामिने नमः धूपोत्सव स्नानं समर्पयामि अभी वो తీసుకోండి ప్లేట్ లో ఉంటుంది అక్కడ టవల్ లో ఉంది ఓం గంధద్వారాందురాధరకాన్ నిత్యపుష్టాన్ కరీషణీ ఈశ్వరేకం సర్వభూతానాం తామిహో భక్వయే శ్రియం त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीय मामृतात् नमो प्रातपतये नमो गणपतये नमः प्रमथपतये